येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। सूत्रार्थो वर्ण्यते यत्र वाक्ये सूत्रानुसारेण शारीरिक स्वपदार्थो वर्ण्यन्ते भाष्यं भाष्ये विदो विदुः। अद्य शुभे दिवसे भगवता पतंजलिना विरचितं व्याकरण महाभाष्यं स्मारं स्मारं द्वितीयहनिके लन् इति माहेश्वरं सूत्रमिदं चर्चिष्यामः, पठिष्यामः, द्रक्ष्यामश्च। लन् अत्रापि हयवरट् तद्वत् अत्रापि एकः प्रश्नः वर्तते भगवतः पतंजलेः अथवा भगवान् पतंजलिः एकं प्रश्नं करोति। कारण કે આમ જોઈએ તો 14 સૂત્રમાં 2 હ છે અને 2 ણ છે, અનુબંધ એક અને એક સૂત્રસ્થ વર્ણમાં। એટલે अत्र भगवान् पतंजलिः प्रश्नं करोति लन् इति माहेश्वरं सूत्रमादाय षष्ठम् इदं सूत्रमस्ति। चतुर्दशेषु सूत्रेषु षष्ठं सूत्रं लन् इति वर्तते। अत्र भगवान् पतंजलिः प्रश्नं करोति अयं ढकारः द्विः अनुबध्यते पूर्वश्चैव परश्च। अयं णकारः अयं णकारः द्विः वारद्वयम् अनुबध्नाति। तत्र प्रथमः णकारः अयुण् इति प्रथमे सूत्रे आयाति, तदनन्तरं षष्ठे सूत्रे नकारः आयाति। अतः भगवान् पतंजलिः प्रश्नं करोति अयं णकारः द्विः अनुबध्यते। तत्र एकः पूर्वः नाम अयुण्, परः नाम लन् सूत्रस्थ णकारः वर्तते, सः णकारः परः वर्तते। अयुण् इति सूत्रे णकारः वर्तते, सः णकारः पूर्वः वर्तते। अतः इममेव विषयं ध्यायं स्मारं स्मारं दर्शं दर्शं भगवान् पतंजलिः अनुबन्धस्य यानि प्रयोजनानि यानि कार्याणि कथयति तानि एव कार्याणि तानि एव प्रयोजनानि अस्माभिः दृश्यन्ते। तत्र अण्ग्रहणेषु इण्ग्रहणेषु च संदेहो भवति। नकारનો 2 વખત ઉલ્લેખ આવે છે, 2 વખત ણ અનુબંધ વર્ણ છે। અયુણમાં ણ છે અને બીજો છે ણ। એટલે સ્વાભાવિક છે કે અણ અને ઈણ પ્રત્યાહારમાં અણ પ્રત્યાહારે ઈણ પ્રત્યાહારે अस्माकं समेषां हृदि संदेहो भवति। अयम् अण् प्रत्याहारः लन् सूत्रपर्यन्तो वर्तते वा अयुण् सूत्रपर्यन्तो वर्तते, तथैव अयम् इण् प्रत्याहारः इ उ इति द्वौ एव वर्णौ आयातः वा लन् सूत्रस्थ पर्यन्तो अयम् इण् प्रत्याहारो वर्तते। अतः अत्र कथयति तत्र अण्ग्रहणेषु इण्ग्रहणेषु च संदेहो भवति पूर्वेण वा स्युः परेण इति। इ उण् अण् अयुण् एतावानेव प्रत्याहारो भवेत् वा लन् सूत्रस्थः प्रत्याहारो भवेत्। अतः इमं संदेहं निरस्यति अनेन प्रकारेण। कथमस्मिंस्तावत् अण्ग्रहणे संदेहः संधि वर्तते। कथमस्मिन् अग्रे तावत् नष्टव्य प्रश्न। तावत् अण्ग्रहणे संदेहः तर्हि कथयति ध्वलोपे पूर्वस्य
अयं ध्रलोपे पूर्वस्य दीर्घोणः इति सूत्रे अण् प्रत्याहारो वर्तते तत्र अण् प्रत्याहारे अ इ उ एते त्रयः वर्णाः आयान्ति वा लण् पर्यन्ताः ये वर्णाः सन्ति तत्र चतुर्दश वर्णाः आयान्ति अण् प्रत्याहारे लण् प्रत्याहारं यावत् अयम् अण् प्रत्याहारो वर्तते तदा अतः कथयति प्रथमं वाक्यम् असन्दिग्धं पूर्वेण न परेण पूर्वेण नाम ऐवुण् इति सूत्रपर्यन्तः अथवा अण् प्रत्याहारे अकारः इकारः उकारः इत्थं त्रयः वर्णाः आयान्ति लण् सूत्रस्थः ये वर्णाः सन्ति ते वर्णाः अस्मिन् अण् प्रत्याहारे न आयान्ति इत्थम् असन्दिग्धम् इति वार्तिकम् एकं कृत्वा इति वार्तिकम् आदाय प्रश्नम् इमं समादधाति असन्दिग्धं पूर्वेण न परेण तर्हि प्रश्नो भवति कथम् अयुण आ सूत्र સુધી જ ન છે પરનો અભાવ છે કેવી રીતે કારણ કે જે અન્ય દીર્ઘ કરે છે પછી આપણે સમજી લઈએ આગળના કારણ કે આમ જોઈએ તો એક ઋને દીર્ઘ થઈ શકે ઋને દીર્ઘ ન થાય કેમ તો કે ઋકારસ્ય દીર્ઘાભાવાत् एकारः ओकारः ऐकारः औकारः इत्थं चत्वारः वर्णाः स्वतः स्वभावतः निसर्गतः दीर्घवर्णाः सन्ति तदनन्तरम् अयवरट् एते विकारिणः वर्णाः न सन्ति अतः न कोऽपि विकारं कर्तुं शक्नोति हकारः यकारः वकारः रेफः तदनन्तरं लकारः अयवरट् इत्थं तु अस्माकं मनसि वर्तते कथं पराभावात् नाम ऐवुण् इति सूत्रपर्यन्तः एव ध्रलोपे पूर्वस्य दीर्घोणः इति अण् प्रत्याहारे ये वर्णाः सन्ति तेषां दीर्घो भवति नाम अकारस्य स्थाने आकारं करोति इकारस्य स्थाने ईकारं करोति उकारस्य स्थाने उकारं करोति अग्रे कर्तुं न शक्नोति कथम् अभावः वर्तते न हि ध्रलोपे परे अणः सन्ति ननु च अयमस्ति तथा तदानीं कथयति अयमस्ति यथा आकूड अत्र आमुषकपूर्वक अग्रे प्रत्यये तदनन्तरं च षष्ठ्वद्बोधः धकारे हकारस्य स्थाने अपि धकारे धकारस्य स्थाने अपि धकारे इत्थम् आकृत् अग्रे अत्र ध्रलोपे ढौठे लोपः पूर्वढकारस्य लोपं सूत्रमिदं करोति ढौठे लोपः डे परे नाम ढकारे परे दस्य लोपः भवति अतः अत्र लोपे सति आतु अग्रे ढलोपे सति अत्र ऋकारस्य स्थाने दीर्घो कथं न भवति तथैव आरूढः इत्थमेव आवूढः तर्हि समाधानं करोति एवं तर्हि सामर्थ्यात् पूर्वेण न परेण अयुण् इति पर्यन्तः एव अण् प्रत्याहारो वर्तते यदि हि परेण स्यात् अण् ग्रहणम् अनर्थकं स्यात् यदि परेण नाम लण् इति सूत्रस्थ पर्यन्तः अण् प्रत्याहारो वर्तते तदा सूत्रमिदं व्यर्थं भवति कथं ध्रलोपे पूर्वस्य दीर्घो अचः इत्थं दीर्घोणः इत्यस्मिन् स्थाने दीर्घो अचः अचने दीर्घ થાય છે એમ કહેવું જોઈએ अथवा एतदपि न ब्रूयात्
अचः हि एतद् भवति किम् अचः एव स्थाने ह्रस्वः भवति दीर्घः भवति प्लुतश्च भवति व्यञ्जनस्य कस्यापि वर्णस्य स्थाने कदाचिदपि ह्रस्वः दीर्घः प्लुतः इत्थम् अतः अकारस्य 18 भेदाः इकारस्य 18 भेदाः उकारस्य 18 भेदाः ऋकार ऋकारयोः 30 भेदाः येषामपि 12 इत्थम् 132 वर्णाः भवन्ति किन्तु अग्रे नास्ति ह्रस्व दीर्घ प्लुत भवतु नाम अनुनासिक अनुनासिक भेदेन एवला लीला इत्थमायाति किन्तु अकारस्य स्थाने दीर्घः नैव लोके न च वेदे दृश्यते कथम् अविकारिणः व्यञ्जनवर्णाः सन्ति विकारिणः अचवर्णाः सन्ति इत्थम् उक्त्वा प्रश्नम् इदं समाप्नोति महाभाष्ये भगवतः पतञ्जलेः इयमेव विशिष्टा वर्तते पूर्वं किमुक्तं तदेव मनसि निधाय अग्रे उत्तरं ददाति किन्तु प्रश्नम् इमम् अत्रैव समाप्नोति इमं प्रश्नम् अत्रैव समाप्नोति अग्रे च कथयति अस्मिन् तर्हि अनुग्रहणे सन्देहः कुत्र केन के परे सति नाम क प्रत्यये परे सति अणः स्थाने ह्रस्वो भवति अत्रापि उत्तरं ददाति असन्दिग्धं पूर्वेण न परेण कुत एतत् पराभावात् इत्थमेव प्रश्नं ददाति त्रीणि उदाहरणानि त्रीणि सूत्राणि इत्थं ददाति नहि के परे अणः सन्ति के परे नाम क प्रत्यये परे सति पूर्वम् अणः नाम अणप्रत्याहारे ये वर्णाः सन्ति ते न सन्ति तर्हि कथयति ननु च अयमस्ति गोका स्वार्थे कन्तृतीये सति गो अग्रे का क प्रत्ययः वर्तते अतः क प्रत्ययो वर्तते अतः अत्र क प्रत्ययं मत्वा गो इति ओकारस्य स्थाने उकारो कथं न भवति कथं केन ह्रस्वमिदं करोति इदं सूत्रं ह्रस्वं करोति ओकारस्य स्थाने उकारः ये च ह्रस्वादेशः इति नियमेन ओकारस्य स्थाने उकारो एव भवति उकार एव भवति तथैव नौका नौ नावो नाव नौ नावो नाव तथैव नौका क प्रत्ययः वर्तते औकारस्य स्थाने अपि ह्रस्वः ये च ह्रस्वादेशे इति सूत्रसामर्थ्यात् वा सूत्रनिर्देशेन वा अनेन नियमेन औकारस्य स्थाने उकारो कथं न भवति अतः वर्तते एवं तर्हि सामर्थ्यात् पूर्वेण न परेण एकमेव समाधानं ददाति यथा द्रव्ये पूर्वस्य दीर्घोचः इत्थं सूत्रं कर्तव्यं तथैव अत्रापि केन नहि इत्यस्य स्थाने केचः इति सूत्रं भूयात् यदि हि परेण स्यात् अनुग्रहणम् अनर्थकं स्यात् केचः इत्येव ब्रूयात् अथवा एतदपि न ब्रूयात् अचो हि एतद् भवति यथा उक्तम् अचो हि एतद् भवति नाम किं ह्रस्वः दीर्घः उक्तः कथम् एते वर्णाः विकारिणः सन्ति अतः अचः विना व्यञ्जनस्य उच्चारणं कदाचिदपि कोऽपि कर्तुं न शक्नोति अतः कथयति अकारो इति माहेश्वरसूत्राणि अनादिसंज्ञार्थानि येषाम् अन्त्याहितः हकारादिषु अकारः उच्चारणः कथम् अचः विना अचं विना अचा विना अचः विना पञ्चमी इत्थं विना इति योगे तिस्रः विभक्तयः भवन्ति द्वितीया तृतीया पञ्चमी च
अतः अचः विना अचा विना वा अचं विना कदाचिदपि व्यञ्जनस्य उच्चारणं भवितुं नार्हति। अतः अकारादिषु अकार उच्चारणार्थः अतः कथयति केच अचो हि एतद् भवति। किम् एतत्? अचः स्थाने एव रसो भवति, अचः स्थाने एव दीर्घो भवति, अचः स्थाने एव प्लुतो भवति। व्यञ्जनस्य स्थाने कदापि रसोऽपि भवितुं नार्हति, दीर्घोऽपि भवितुं नार्हति, प्लुतोऽपि भवितुं नार्हति। इत्थं प्रश्नम् इमम् अत्रैव स्थापयति। समाधानम् अग्रे करिष्यति। इत्थं त्रीणि सूत्राणि अत्र प्रदत्तानि सन्ति। त्रीणि कथं? सूत्रद्वयं तत्र पूर्वमासीत् ध्रलोपे पूर्वस्य दीर्घोणः, तदनन्तरं केणः अग्रे तृतीयं सूत्रमिदं वक्ष्यति। अस्मिन् तर्हि अण्ग्रहणे सन्देहः। अस्मिंस्तर्हि अण्ग्रहणे सन्देहः। अस्मिन् तर्हि अण्ग्रहणे सन्देहः। कुत्र? अणो अप्रगृह्यस्य अनुनासिकः। अप्रगृह्यस्य अणः अनुनासिको भवति। अप्रगृह्यस्य अणः अनुनासिको भवति। अत्रापि उत्तरं तथैव ददाति। असन्दिग्धं पूर्वेण न परेण कुत एतत् तर्हि कथयति पराभावः। न हि पदान्ताः परे अणः सन्ति। ननु चयमस्ति यथा कर्तृ पदान्तः ऋकारः वर्तते, सः ऋकारः अण्प्रत्याहारे आयाति। एवं तर्हि कथयति पूर्ववत् सामर्थ्यात् पूर्वेण न परेण यदि हि परेण स्यात् अण्ग्रहणं व्यर्थम् अथवा अणो प्रगृह्यस्य अनुनासिकः इति सूत्रस्य स्थाने अचो प्रगृह्यस्य अनुनासिकः सूत्रमिदं कर्तव्यम् इत्येव ब्रूयात्। अथवा एतदपि न ब्रूयात्, अचः एव प्रगृह्याः भवन्ति। प्रगृह्यसंज्ञां अकारादयः एव प्रगृह्यसंज्ञां लभन्ते। अचामेव नवानां वर्णानां प्रगृह्यसंज्ञा भवति। भवतु नाम केनापि भवेत्, केनापि सूत्रेण भवेत्। इत्थम् इमं प्रश्नम् अत्रैव स्थापयति। उत्तरम् अग्रे दास्यति। इत्थम् उक्तम्। अचः एव ह्रस्वः दीर्घः प्लुतः। अचः स्थाने एव ह्रस्वः दीर्घः प्लुतः भवति। अग्रे कथयति अस्मिंस्तर्हि अण्ग्रहणे सन्देहः। कुत्र? पुरण्ड्रपर। तत्र प्रथमम् उक्तं सूत्रं ड्रलोपे पूर्वस्य दीर्घोणः केणः अणो प्रगृह्यस्य अनुनासिकः। अग्रे कथयति पुरण्ड्रपरः। नाम ऋकारस्य स्थाने कदा केनापि सूत्रेण कदाचित् अण् भवति, सः अण् रपरः भवति। यथा तवलकारः अत्र लकारः जातः। यथा कथयति असन्दिग्धं पूर्वेण न परेण कुत एतत् पराभावः। न हि उः स्थाने परे अणः सन्ति। इत्थं कृत्वा समाधानं करोति। तदा कथयति ननु च अयम् अस्ति। ननु च अयम् अस्ति। यथा धातु अग्रे अंशः। धातु अग्रे अंशः ऋकारस्य स्थाने रेफादेशो इकोयण च इति सूत्रेण भवति। केन? इकोयण च इति सूत्रेण धातु अग्रे अंशः रूपमिदं भवन्तः सर्वे जानन्ति। कथं? शास्त्रे तृतीयाः सन्ति। कौमुदी सम्पूर्णा अधीता वर्तते। अधीता युष्माभिः वर्तते, भवद्भिः वर्तते आगमः। अतः धातृ अग्रे अंशः वा धातृ अग्रे अंशः वा ऋ अग्रे आकृतिः ऋ इत्यस्य स्थाने लकारो भवति। धातृ अग्रे अंशः तत्र ऋकारस्य स्थाने रेफादेशो भवति। अतः अत्र कथयति कर्तृर्थं हरत्रार्थम्। इदम् उदाहरणं ददाति। कर्तृ अग्रे अर्थ, कर्तृ अग्रे अर्थ।
अत्र ऋकारस्य स्थाने रेफादेशम् इकोणचि सूत्रमिदं करोति अत्रापि रपरो भवेत् हर्तृ अग्रे अर्थम हर्त्रर्थम तर्हि कथयति किं च स्यात् यदि अत्र रपरत्वं स्यात् कदाचित् अत्र भवेत् कदाचित् अत्र भवेत् कर्तु अग्रे कर्तृर्थं भवति कर्तु तथैव हर्तृ अग्रे अर्थम् अत्र कदाचित् रपरो भवति अत्र कदाचित् रपरो भवति किं च स्यात् यदि अत्र रपरत्वं स्यात् तर्हि कथयति द्वयोः रेफयोः श्रवणं प्रसज्येत कदाचित् रपरो भवति तर्हि एकः रेफः वर्तते इकोणचि इति सूत्रेण ऋकारस्य स्थाने रकारः कृतः रेफः कृतः चेत् अनेन रपरो भवति तर्हि रेफद्वयस्य श्रवणं भवितुमर्हति तर्हि कथयति हलो यमां यमीलोपः इत्यनेन यं प्रत्याहारे रेफः आयाति हयवट् इत्यत्रोक्तं हरयवट् इति सूत्रं भवेत् तत्रापि किञ्चित् परिवर्तनं भवेत् किन्तु अत्र अतः कथयति हलो यमामि लोपः इत्येवम् एकस्य अत्र लोपो भविष्यति तर्हि कथयति अतः इत्थमेव लोपं भविष्यति किन्तु कथयति विभाषा सलोपः विभाषा श्रवणं प्रसज्येत कदाचित् लोपं करोति तदा एकस्य रेफस्य श्रवणं भवति कदाचित् विकल्पेन लोपं तत्सूत्रं करोति अतः यदा लोपं न करोति तदा द्वयोः रेफयोः श्रवणं भवति अयं तर्हि नित्योलोपः रोरि अथवा रोरि रेफस्य लोपो भवति रि नाम रेफे परि अतः अत्र कथयति रोरि इति पदान्तस्य इत्येवं सः पदान्तस्य रेफस्य लोपं रोरि इति करोति न शक्यः स पदान्तस्य इत्येवं विज्ञातुम् यह तर्हि लोपो भवति यथा उक्तम् अचीकमति यो न जानाति वर्वरि